अथ सेव्यप्रसादे स्थलम् सेव्यो गुरुः समस्तानां सेव्यो गुरुः समस्तानां शिव एव न संशयः शिव एव न संशयः प्रसादोऽस्य परानन्द प्रसादोऽस्य परानन्द प्रकाशः परिकीर्त्यते प्रकाशः परिकीर्त्यते सेव्यो गुरुस्मृतो ह्यस्य सेव्यो गुरुस्मृतो ह्यस्य प्रसादोऽनुभवो मतः प्रसादोऽनुभवो मतः तदेकावेशरूपेण तदेकावेशरूपेण तद्वान् सेव्य प्रसादवान् तद्वान् सेव्य प्रसादवान् गुरुदेवः परं तत्त्वम् गुरुदेवः परं तत्त्वम् परतत्त्वं गुरुः स्मृतः परतत्त्वं गुरुः स्मृतः तदेकत्वानुभावेन तदेकत्वानुभावेन न किञ्चिदवशिष्यते न किञ्चिदवशिष्यते अपरिच्छेद्यमात्मस्थम् अपरिच्छेद्यमात्मस्थम् अवाङ्मनसगोचरम् अवाङ्मनसगोचरम् आनन्दं पश्यतां पुंसाम् आनन्दं पश्यतां पुंसाम् रतिरन्यत्र का भवेत् रतिरन्यत्र का भवेत् नानामृतेन तृप्तस्य नानामृतेन तृप्तस्य किमन्यैर्भोज्यवस्तुभिः किमन्यैर्भोज्यवस्तुभिः नानादेव परानन्दम् नानादेव परानन्दम् प्रकाशयति सच्छिवः प्रकाशयति सच्छिवः मुक्तिरेव परा तृप्तिः मुक्तिरेव परा तृप्तिः सच्चिदानन्दलक्षणा सच्चिदानन्दलक्षणा नित्यतृप्तस्य मुक्तस्य नित्यतृप्तस्य मुक्तस्य किमन्यैर्भोगसाधनैः किमन्यैर्भोगसाधनैः न बाह्यं कर्म तस्यास्ति न बाह्यं कर्म तस्यास्ति न चान्तर्नैव कुत्रचित् न चान्तर्नैव कुत्रचित् शिवैक्यज्ञानरूढस्य शिवैक्यज्ञानरूढस्य देहभ्रान्तिं विमुञ्चतः देहभ्रान्तिं विमुञ्चतः न कर्मबन्धेन तपो विशेषे न कर्मबन्धेन तपो विशेषे न मन्त्रयोगाभ्यसने तथैव न मन्त्रयोगाभ्यसने तथैव ध्यानेन बोधे च तथात्मतत्त्वे ध्यानेन बोधे च तथात्मतत्त्वे मनः
प्रवृत्तिः परयोगभाजाम् मनः प्रवृत्तिः परयोगभाजाम् इति सेव्यप्रसादिस्थलम् ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्रीशिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायां शिवाद्वैतविद्यायां शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्यसंवादे श्रीरेणुकागस्त्यसंवादे वीरशैवधर्मनिर्णये वीरशैवधर्मनिर्णये श्रीशिवयोगी शिवाचार्य विरचिते श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्रीसिद्धान्तशिखामणौ लिङ्गस्थलान्तर्गतप्राणलिङ्गिस्थले लिङ्गस्थलान्तर्गतप्राणलिङ्गिस्थले आत्मस्थलादि नवविधस्थलान्तर्गतप्रसङ्गो नाम नवविधस्थलान्तर्गतप्रसङ्गो नाम 18 परिच्छेदः 18 परिच्छेदः